मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। ओम सर्वेभ्यः श्रोतृभ्यः नमः। इदानीं वयम् अग्रे पठामः। ततः पूर्वं प्राक् पठितं स्मरामः। पूर्वपाठे पठितं स्मरामः। गतपाठे अस्माभिः बहुव्रीहि समास प्रकरणस्य सप्तम्युपमान पूर्वपदस्योत्तरपदलोपश्च इति सूत्रं पठितम् इति वार्तिकं पठितम्। ततः संघातविकारषष्ठ्याश्चोत्तरपदलोपश्च इति अपरं वार्तिकं किञ्चन पठितम्। अस्ति क्षीरादयः इति च अन्यदेकं वार्तिकं पठितम्। तत्र सप्तम्युपमानपूर्वपदस्योत्तरपदलोपश्च इत्यत्र सप्तमी पूर्वपदस्योत्तरपदलोपस्य उदाहरणं दृष्टं। कंठे कालः, कंठेस्थः कालः, कंठे कालः। उपमानपूर्वपदस्योत्तरपदलोपश्च इत्यस्य उदाहरणं दृष्टम्। उष्ट्रमिव मुखं यस्य सः उष्ट्रमुखः। एवमेव संघातविकारषष्ठ्याश्चोत्तरपदलोपश्च इत्यस्य उदाहरणद्वयं दृष्टम्। केशचूडः अपि च तत्र अलङ्कारार्थ केशचूडः अपि च सुवर्णालङ्कारः। सत्यं सुवर्णालङ्कारः इति अन्यदुदाहरणम्। अस्ति क्षीरादयः इत्यस्य तु अस्ति क्षीरागौः इति उदाहरणं दृष्टमेव। ततः परं स्त्रियाः पुंवद्भाषित पुंस्कादनुं समानाधिकरणे स्त्रियामपूर्णी प्रियादिषु इति यत् सूत्रं वर्तते, तस्मिन् सूत्रे तत्र पदच्छेदः अपि च भाषितपुंस्कादनून् इति पदे विग्रहविचारः। किञ्च भाषितपुंस्कः नाम कः, भाषितपुंस्कशब्दः नाम कः इत्यस्मिन् विषये च चर्चा विहिता। इदानीं वयं तस्य सूत्रस्य एव अर्थप्रपञ्चे स्मः। नाम तस्य अर्थः कः, अग्रे च कथं तत्र उदाहरणेषु स्पष्टता भविष्यति, संगतिः सूत्रस्य भविष्यति, तत्सर्वं द्रष्टव्यम् अस्ति। सद्यः अर्थः तत्र अस्माभिः कर्तव्यः वर्तते। अस्तु, तत्र भाषितपुंस्कविषये तु उक्तमेव। अत्रापि व्याख्यात्रा स्मारितं। किं भाषितः पुमान् येन तद्भाषितपुंस्कं तद् अस्य अस्ति इति अर्षाद्यच्। नाम मधुवर्थे अचा भाषितपुंस्कः इति सिद्ध्यति। भाषितपुंस्क इति शब्दः सिद्ध्यति। तृतीयादिषु भाषितपुंस्कं पुंवदगालवस्य इत्यत्र व्याख्यातमेतत्। नाम तत्र अस्माभिः इदं विस्तरेण व्याख्यातम् इति व्याख्याता कथयन् अस्ति। तदाह तुल्यप्रवृत्तिनिमित्त इति तत्र नाम सूत्रार्थः इत्थम् उच्यमानः वर्तते। किं तदेव तुल्यप्रवृत्तिनिमित्ते यद् उक्तपुंस्कं नाम भाषितपुंस्कं तस्मात् परः ऊङः अभावः यत्र तथाभूतस्य स्त्रीवाचकशब्दस्य अर्थात् व्याख्याता कथयति तत्र स्त्रीलिङ्गस्य इत्यर्थः। स्त्रीवाचकशब्दस्य पुंवाचकस्य इव तत्र किं कथयति, स्त्रीवाचकशब्दस्य इत्यत्र इतोपि कथयन्नस्ति, स्पष्टीकुर्वन्नस्ति विषयं। नाम स्त्रियाः इति षष्ठ्यन्तं न स्त्रीप्रत्यय
परम् इति भावः। स्त्रियाः इत्यनेन स्त्रीप्रत्ययः न ग्राह्यः, परन्तु स्त्रीलिङ्गे विद्यमानः शब्दः ग्राह्यः। न षष्ठ्यन्तम् तत्र न स्त्रीप्रत्ययपरम् इति भावः, परन्तु अग्रे तत्र स्त्रीलिङ्गस्य एव ग्रहणं तत्तु उक्तमेव। पुंवदिति रूपातिदेशः पुंसः इव पुंवदिति षष्ठ्यन्ताद् वतिः। पुंसः इव पुंवत् इति तत् व्याख्यान विग्रहवेलायामपि उक्तः सः विषयः। तदाह अग्रे किमाह सूत्रार्थे पुंवाचकस्य इव रूपं स्यात्। नाम पुंवाचकस्य इव रूपं स्यात् समानाधिकरणे। अधुना सूत्रार्थस्य एतावतः अंशस्य विषये कथयन्नस्ति। स्त्रियाम् इति कदा स्त्रीलिङ्गे उत्तरपदे इति अग्रे उच्यमानं वर्तते। तत्र कथयति स्त्रीलिङ्गे उत्तरपदे इति अर्थः कुतः आगतः? सूत्रे स्त्रियाम् इति पदनिवेशद्वारा आगतः। अत्रापि तथैव किं कथयति? स्त्रियाम् इति सप्तम्यन्तमपि न स्त्रीप्रत्ययन्तम्, किन्तु स्त्रीलिङ्गपरम् एव। प्रकृते स्त्रियाम् इत्यनेन प्रत्ययः न ग्राह्यः। स्त्रीप्रत्ययप्रकरणे पठिताः प्रत्ययाः न ग्राह्याः, अपि तु स्त्रीलिङ्गशब्दः कश्चन ग्राह्यः, यः भाषितपुंस्कः भवति इति। तच्च अलुगुत्तरपदे इत्यधिकृते उत्तरपदे अन्वेति। अलुगुत्तरपदे इत्यस्मात् उत्तरपदे इति आयाति खलु, तत्र अस्य अन्वयः वर्तते। कस्य? स्त्रियाम् इत्यस्य। स्त्रियाम् इत्यनेन किं बोध्यते? स्त्रीलिङ्गशब्दः बोध्यते इत्यर्थः। तदाह किमाह स्त्रीलिङ्गे उत्तरपदे नाम सूत्रार्थकरणवेलायाम् नाम तदे पुंवद्भावः स्त्रीलिङ्गे उत्तरपदे परतः एव भविष्यति इति। अग्रे कथयति अपूर्णीप्रियादिषु इत्येतद्व्याचष्टे। तत्र सूत्रे इतोपि खलु अस्ति अंशः, सूत्रांशः कः? अपूर्णीप्रियादिषु। तत्र कथं विग्रहः ज्ञातव्यः? तस्य विग्रहः अधुना कर्तव्यः अस्ति अस्माभिः। तदेव कथमिति चेत् प्रिया आदिर्येषां ते प्रियादयः। समीचीनं। बहुव्रीहिः भवति। पूरणी च प्रियादयश्च पूरणी प्रियादयः। इतरेतर योगद्वन्द्वः भवति। न पूर्णी प्रियादयः अपूर्णी प्रियादयः। नै तत्पुरुषसमासः भवति। तेषु अपूर्णी प्रियादिषु। एवम् अस्य पदस्य विग्रहः तत्र कर्तव्यः। तदाह किमाह स्त्री न किमुच्यते व्याख्यात्र अपूर्णी प्रियादिषु इति एतद्व्याचष्टे। नाम तस्य व्याख्यानं करोति। कथं करोति? न तु पूरण्यां प्रियादौ च परतः इति। नाम यत्कार्यम् उक्तमेतावता, नाम तत्र तुल्यप्रवृत्तिनिमित्ते यदुक्तपुंसकं तस्मात् परः ऊङः अभावः यत्र तथा भूतस्य स्त्रीवाचकस्य शब्दस्य पुंवाचकस्य एव रूपं स्यात् समानाधिकरणे स्त्रीलिङ्गे उत्तरपदे। तत्र उत्तरपदे यत् स्त्रीलिङ्गं वर्तते, नाम उत्तरपदं यत् स्त्रीलिङ्गं वर्तते, तत् पूरण्यां प्रियादिषु च परतः न स्यात्। नाम तत् प्रत्ययत्वेन पूर्णार्थकप्रत्ययान्तत्वेन स्त्रीलिङ्गे, अपि च प्रियादिगणपठितः सः शब्दः स्त्रीलिङ्गः न स्यात् इति। तदेव कथयति व्याख्यात अग्रे पूरणीविषये स्पष्टीकुर्वन्नस्ति। पूरणीति स्त्रीलिङ्गनिर्देशात् स्त्रीलिङ्गः पूरणप्रत्ययान्तविवक्षितः इति ज्ञेयम्। तत्र निषेधः उक्तः खलु अपूर्णी प्रियादिषु। नाम उत्तरपदरूपेण तादृशमेव स्त्रीलिङ्गस्थं पदमपेक्षितं यत् पूर्णप्रत्ययान्तः न स्यात्। पूर्णप्रत्ययान्तः तद्धितेषु पठिष्यन्ते, यथा तस्य पूरणे डट् इत्यादयः। तस्यैव तत्र
थुकागमः मठ आगमः इत्यादि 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 व्यवस्था अस्माभिः अग्रे पठिष्यते। एवं तत्र पूर्णार्थे सा व्यवस्था अग्रे अस्माभिः पठिष्यते। तमट् डट् एतादृशाः प्रत्ययाः तद्धितेषु पठिष्यन्ते, येन प्रथमः द्वितीयः तृतीयः तीय इत्यपि भवति पूर्णार्थः। द्वितीयः तृतीयः चतुर्थः पञ्चमः षष्ठः सप्तमः एकादशः विंशतितमः एतादृशाः प्रयोगाः अग्रे पठिष्यन्ते। तर्हि पूर्णार्थक प्रत्ययान्त स्त्रीलिङ्गशब्दः उत्तरपदत्वेन न भवतु इति तत्र एकः निषेधः उक्तः। अपि च प्रियादिषु नाम प्रियादिगणपठितः स्त्रीलिङ्गशब्दः अपि तत्र न भवतु। प्रियादिगणे ये शब्दाः सन्ति पठिताः तेषां शब्दानां कानिचन उदाहरणानि अत्र प्रदत्तानि वर्तन्ते। केषाञ्चन उदाहरणानां तत्र वस्तुतः अन्येपि के शब्दाः भवन्ति इति एकवारम् अस्माभिः गणपाठः शक्यते द्रष्टुम्। तत्र षष्ठाध्यायस्य तृतीयपादस्य 34 इदं सूत्रं भवति। अतः सकृत् गणपाठे मया दृष्टिः क्रियमाणा वर्तते। 34 सूत्रम् आम् सत्यं। प्रियादिगणे केचन शब्दाः वर्तन्ते। ते शब्दाः के ते अधुनैव अस्माभिः पठितुं शक्यन्ते। किञ्चित् अग्रे पठनवेलायां न तद् प्रत्युदाहरण विचारसमये अस्माकं तत्र स्पष्टता भविष्यति। तत्र शब्दाः इत्थं सन्ति: प्रिया, मनोज्ञा, कल्याणी, सुभगा, दुर्भगा, भक्तिः, सचिवा, स्वसा, स्वा, कान्ता, क्षान्ता, समा, चपला, दुहिता, वामना, तनया इति प्रियादिः। एते प्रत्ययाः प्रियादि गणे गणपठिताः वर्तन्ते सूत्रकारेण अथवा गणपाठकारेण पाणिनि महर्षिणा पाणिनिना। एवं खलु? एवं तर्हि तत्र सूत्रार्थः ज्ञातः भवति। तत्र कथयति तुल्ये प्रवृत्तिनिमित्ते इति किम् कुटीभार्यः। प्रत्युदाहरण विचारः कश्चन आदौ एव व्याख्यात्रा कृतः वर्तते। एतावता अस्माभिः उदाहरणमेव न दृष्टं वर्तते। आदौ उदाहरणचर्चां कृत्वा ततः परं प्रत्युदाहरणविचारः कर्तव्यः इति मम भाति। अस्तु, तथापि वयं व्याख्यां पुरस्कृत्य पठन्तः स्मः इति कृत्वा अस्य प्रत्युदाहरणविचारमेव आदौ पश्यामः। किं तुल्ये प्रवृत्तिनिमित्ते इति किम्? तत्र कुटीभार्यः इति उच्यते। कुतः कथयति? अत्र पुंस्त्वं न भवति। नाम कुटी इति शब्दस्य तत्र पुल्लिङ्गत्वं न भवति। कुटीभार्या यस्य सः कुटीभार्यः, सः कुटभार्यः इति न भवति। यथा रूपवती भार्या यस्य सः रूपवद्भार्यः इति उदाहरणं यथा अग्रे पठिष्यते, तद्वद् कुटीभार्या यस्य सः कुटभार्यः इति न भवति। तत्र कारणं कुतः? कुटीशब्दः घटे पुल्लिङ्गः, घटार्थे पुल्लिङ्गः वर्तते। गेहे तु स्त्रीलिङ्गः इति प्रवृत्तिनिमित्तभेदात् इति। प्रवृत्तिनिमित्तत्वं कथं भिद्यते इति। कुटे यत् कुटत्वं वर्तते, नाम तत्कुटत्वं घटार्थे गम्यमाने एव वर्तते। तत्र तस्य पुल्लिङ्गत्वं वर्तते। परन्तु घटार्थे यत् कुटत्वं वर्तते, कुटे कुटत्वं यद् वर्तते, तद् लिङ्गान्तरे नास्ति। नाम स्त्रीलिङ्गे नास्ति। स्त्रीलिङ्गे कुटे कुटत्वं तत्र
गेहार्थे वर्तते न तु घटार्थे वर्तते। अतः एवं अर्थभेदकारणात् प्रवृत्तिनिमित्तभेदात् च तत्र कुटी इत्यस्य पुंवद्भावत्वेन कुट इति न भवति इति प्रत्युदाहरणमत्र एतद् प्रकृते प्रदत्तम्। इदं प्रत्युदाहरणं भवन्तः उदाहरणानि दृष्ट्वा पश्चात् चिन्तयन्ति यदि इतोपि स्फुटतां विषयः यास्यति। अग्रे कथयति स्त्रीप्रत्ययः पुंवत् स्यात् इत्युक्ते तु स्त्रीप्रत्ययस्य लोपः पर्यवस्येत् इति खलु। नाम तत्र स्त्रियाः पुंवद्भाषते तत्र स्त्रियाः इत्यनेन अपि च स्त्रियामपूर्णी प्रियादिषु तत्र स्त्रियाम् इति इत्यनेन नाम उभयत्रापि सूत्रे स्त्रीशब्दः षष्ठ्यन्तः यः प्रयुक्तः स्त्रियाः इति, स्त्रियाम् इत्यत्र च सप्तम्यन्तः यः शब्दः प्रयुक्तः स्त्री इति, तत्र उभयत्रापि स्त्रीप्रत्ययस्य ग्रहणं न अपि तु स्त्रीलिङ्गशब्दस्य ग्रहणं तत्र। यदि तत्र प्रत्ययं गृह्णीमः तर्हि कापत्तिः तद् कथयन्नस्ति। किम् स्त्रीप्रत्ययः पुंवत् स्यात् इत्युक्ते तु स्त्रीप्रत्ययस्य लोपः पर्यवस्येत्। नाम यः स्त्रीप्रत्ययः तस्यैव लोपः स्यात्। ततः किं स्यात् ततः कथयति ततश्च पट्वी भार्या यस्य सः पटुभार्यः इत्यत्र उत्तरपदं परनिमित्तम् आश्रित्य नाम भार्या इति उत्तरपदं परनिमित्तम् आश्रित्य ङीषः लोपे सति खलु। तर्हि पट्वी भार्या इति स्थितौ पट्वी इत्यत्र विद्यमानः ङीष् यः अस्ति तस्य लोपः भविष्यति कदा यदि तत्र स्त्रियाः इत्यनेन स्त्रीप्रत्ययस्य यदि ग्रहणं कृतं लोपे सति तस्य अचः परस्मिन् पूर्वविधौ इति स्थानिवत्वात् नाम यः ईकारः लुप्तः सः अचः परस्मिन् पूर्वविधौ इत्यनेन स्थानिवत्वात् तत्र आश्रितः भविष्यति यण स्यात्। तत्र पटु इत्यत्र टकारात् उकारः यः अस्ति तस्य यण स्यात् नाम उकारस्य व इति स्यात्। ततः रूपं किं स्यात् पट्वभार्यः इति अनिष्टप्रयोगः स्यात्। अतः पट्वभार्यः इति अनिष्टप्रयोगः यथा न स्यात् पटुभार्यः इति पट्वी इत्यस्य पुंवत्वं विधाय पटुभार्य इत्येव रूपं यथा लभ्येत तदर्थं तत्र स्त्रियाः इत्येन स्त्रीलिङ्गस्य प्रत्ययस्य ग्रहणं न कर्तव्यमपि तु तत्र स्त्रीलिङ्गे विद्यमानस्य शब्दस्य ग्रहणं तत्र शब्दस्य ग्रहणं भवति इत्यर्थः एव तत्र स्वीकर्तव्यः। ततः तस्य समग्रस्य शब्दस्य पुंवद्भाव विधानानन्तरम् अपेक्षितानि रूपाणि साधनीयानि इति अर्थः। अस्तु एतावता तत्र प्रत्युदाहरणद्वयम् उक्त्वा इदानीं पुस्तके प्रदत्तानि उदाहरणानि आलोचयति ग्रन्थकारः समालोचयति अथवा व्याख्याति ग्रन्थकारः। किं कथयति ह्रस्व इति नाम मूले उक्तं किमुक्तं गोस्त्रियोः इति ह्रस्वः उदाहरणं निर्मातव्यमस्ति तत्र चित्रगुः इति। तत्र चित्रागावः यस्य इति विग्रहे सः विग्रहः अलौकिकविग्रहः मूले कृत एव अस्ति इति विग्रहे अत्र इदानीं कश्चन विचारः अस्ति ध्यानेन श्रोतव्यम्। बहुव्रीहि समासे सुब्लुकी बहुव्रीहि समासः केन इति चेत् अनेकमन्यपदार्थे इत्यनेन बहुव्रीहि समासः। बहुव्रीहि समासे सुब्लुकी समासानन्तरं प्रातिपदिकसंज्ञा ततः प्रातिपदिकसंज्ञा केन कृत्तद्धितसमासाश्च ततः सुब्लुकु सुपोधातु प्रातिपदिकयोः किमवशिष्टं चित्रा गो इति अवशिष्यते खलु। सुब्लुकि सति अनेकम् इति प्रथमान्त निर्दिष्टतया एवं खलु क्व तत्र अनेकमन्यपदार्थे इति तत्र अनेकम् इति प्रथमान्तं वर्तते। अतः तेन प्रथमान्तेन निर्दिष्टपदद्वयमपि उपसर्जनसंज्ञां भजते। अस्तु निर्दिष्टतया विग्रहे नियतविभक्तितया वा
विग्रहे नियत विभक्तितया उपसर्जनत्वे सति नियत विभक्तित्वं कस्य चित्रा इत्यस्य उपसर्जनत्वे सति चित्रगो शब्दस्य ओकारस्य गोस्त्रियोरुपसर्जनस्य इत्युकारः ह्रस्वः इत्यर्थः। अतः चित्रगु चित्रागु इति आयाति, एवं खलु। तत्र च चित्रागो इत्यवस्थायामेव चित्रा इत्यस्य पुंवद्भावः अपि वक्तव्यः वा न वा? पुंवद्भावः तत् पुंवद्भावचर्चा अस्य उदाहरणस्य व्याख्यात्रा अत्र न कृता वर्तते। नाम तत्र विषयः अनन्तरम् अन्ते वदिष्यति। बहुव्रीहौ ह्रस्वत्वे चित्राशब्दस्य पुंवत्वमिति। अस्तु अस्तु, अग्रे वदिष्यति। तर्हि वयमपि तत्रैव विचारं कुर्मः। अधुना व्याख्याता यथा गच्छन्नस्ति तथैव गच्छामः। भवतु। इति उकारः ह्रस्वः। का स्थितिः आयाता? चित्रागु इति स्थितिः आगता वर्तते। तत्र कश्चन विचारः इदानीं पश्येत्। अग्रे किं कथयति पश्यन्तु। ननु चित्रागावः इति लौकिक समासाभ्युपगमे सुपोलुकः प्राक् चित्रा अस् इत्यत्र पूर्वसवर्णे नाम चित्रागावः इति लौकिक विग्रहः खलु कृतः। ततः तत्र समासः कृतः। समासानन्तरं तत्र सुपः लुक् यः अस्ति तस्य सुपः लुकः प्रागेव का स्थितिः वर्तते? सुपः लुकः प्राक् का स्थितिः वर्तते? चित्रा अस् गो अस् इति स्थितिः खलु वर्तते। तत्र चित्रा अस् नाम जस्, जसः एव खलु अस् इति अवशिष्यते। जकारस्य तु लोपः भवति प्रातिपदिक इतसंज्ञत्वात् चुटु इति इतसंज्ञत्वात् लोपः भवति, सः तत्र न तिष्ठति। अतः चित्रा अस् गो अस् इति स्थितिः अस्ति। तत्र चित्रा अस् इत्यत्र पूर्वसवर्णे दीर्घे, एवं खलु, पूर्वसवर्णदीर्घः जायते नाम लुकः प्रागेव पूर्वसवर्णदीर्घस्य प्राप्तिः अस्ति। तर्हि पूर्वसवर्णदीर्घः यदि जायेत तर्हि चित्रास् इति स्यात्। गो अस् इत्यत्र पूर्वरूपे च एकादेशे कृते एङ्गः पदान्तात् अति, एवं खलु। पूर्वरूपे एकादेशे कृते तस्य परादित्वेन योऽयमेकादेशः सः पूर्वस्यादिवत् स्यात् परस्यादिवत् स्यात् पूर्वस्यान्तवत् स्यात् इति। तर्हि उभयत्रापि एकादेशः जातः वर्तते। चित्रा अस् इत्यत्र पूर्वसवर्णदीर्घः जातः वर्तते, अपि च तत्र पूर्वसवर्णदीर्घ एकादेशः जातः वर्तते। गो अस् इत्यत्र पूर्वरूप एकादेशः जातः वर्तते, एवं खलु। तर्हि तत्र कथयति यः एकादेशः जातः अस्ति तस्य परादित्वेन योऽयमेकादेशः सः परस्य आदिवत् स्यात् इत्यस्मिन् विषये अस्माभिः अन्तादिवच्च इत्यत्र पठितम् आसीत्, भवन्तः स्मरेयुः। परादिवत्वेन आसः लुकि, खलु। परादिवद्भावः यदा जातः अन्तादिवच्च इत्यनेन तदा आसः लुक् भवति, ततः पश्चात् आसः लुक् भवति, नाम सवर्णदीर्घं विधाय आसः लुक् भविष्यति। तर्हि दीर्घास् इत्यत्र यदि चित्रास् इत्यत्र यदि आसः लुक् सम्पन्नः तर्हि किम् अवशिष्टं? चितृ इति, चि चि त् ऋ इति रेफान्तत्वमेव अवशिष्यते। यदि आसः लुक् तत्र परादित्वेन परादिवद्भावेन यदि जातः। चित्रशब्दे अकारः न श्रूयेत, नाम चित्रशब्दे अकारस्य श्रवणमेव न स्यात् यदि पूर्वसवर्णदीर्घस्य आदौ प्रवृत्तिः स्यात्। पूर्वसवर्णदीर्घः अनन्तरं यदि तत्र लुक् प्रवर्तेत तर्हि अग्रे कथयति चित्रगुरित्यत्र उकारश्च न श्रूयेत। कुतः? तत्र पूर्वरूपमेकादेशः कः जातः वर्तते? गो अस्
गोस् इति खलु सिद्धं तत्र साधितं वर्तते पूर्वरूप एकादेशत्वेन। तथा चेत् तत्रापि परादिवद्भावेन ओस् इत्यस्य लोपः स्यात् एवं खलु। तथा चेत् तत्र अपि किम् अवशिष्येत ग इति हल् रूपः ग इत्येतावान् एव विषयः तत्र इत्येतावान् एव वर्णः तत्र व्यञ्जनरूपः वर्णः तत्र अवशिष्येत। तत्र च ओकारः एव न स्यात् तर्हि नाम तत्र पूर्वरूपानन्तरं लुकः प्रवृत्त्या ग इत्येव अवशिष्येत इत्यर्थः। तर्हि तत्र ओकारः एव न स्यात् तर्हि ह्रस्वः कस्य कर्तव्यः? ह्रस्वः एव न स्यात् तर्हि ह्रस्वान्तत्वम् एव न लभ्येत। तर्हि आहत्य किं लभ्येत? चित्र ग इति लभ्येत। अग्रे कथयति पूर्वान्तवद्भावे तु एतावता तु परादिवद्भाव विषयिणी चर्चा कृता। इदानीं पूर्वान्तवद्भावः यदि क्रियेत तर्हि किम्? पूर्वान्तवद्भावे तु परिशिष्टस्य सकारमात्रस्य सुप्त्वाभावात् लुक् न स्यात् इति आह। नाम कृत एकादेशयोः अनयोः नाम सवर्णदीर्घस्य अपि च पूर्वरूपस्य पूर्वान्तवद्भावः यदि कृतः, यथा अन्तादिवच्च इत्यनेन पूर्वान्तवद्भावोऽपि खलु क्रियते। पूर्वान्तवद्भावः यदि कृतः तर्हि अवशिष्टः कः? स इत्येव खलु अवशिष्टः। यतः स इत्यस्य तु तत्र सवर्णदीर्घो वा पूर्वसवर्णो वा एकादेशः न क्रियते खलु। अतः स तु तथैव तिष्ठति। स यः वर्तते तस्य तु सुप्तुम् एव नास्ति। सुप्तुम् नास्ति तर्हि सुको धातु प्रातिपदिक एव इत्यस्य लुक् एव न स्यात्। लुक् यदि न स्यात् तर्हि तत्र चित्रस् इति अपि च गस् इति किमपि अनिष्टता एव लभ्येत इत्यत आह। किम् आह? चित्रा अस् गो अस् इति नाम एतावन्तम् आशयं प्रकटयन् तत्र विशेषेण अलौकिकविग्रहं प्रकटितवान्। किमर्थं प्रकटितवान्? तत्र इदं तस्य विवक्षितम् अस्ति, इदं स्वारस्यं वर्तते इति कथयति। गोशब्दस्य स्त्रीलिङ्गत्वात् तद्विशेषणत्वाच्च चित्रेति स्त्रीलिङ्गनिर्देशः। नाम गोशब्दः प्रकृते स्त्रीलिङ्गे प्रयुक्तः वर्तते, अतः चित्रा इति स्त्रीलिङ्गं तस्य विशेषणरूपं प्रकृते निर्दिष्टं वर्तते। अस्तु, तर्हि पूर्वान्तवद्भावः अपि च तत्र किं परादिवद्भावः अथवा परादिवद्भावः पूर्वान्तवद्भावः यः प्राप्यमाणः वर्तते प्रकृते सः च कथं प्राप्यमाणः वर्तते? लुकः प्रागेव सवर्णदीर्घस्य प्राप्त्या, लुकः प्रागेव च पूर्वरूपस्य प्राप्त्या। यः परादिवद्भावः अपि च अन्तादिवद्भावः यः प्राप्यमाणः वर्तते तेन पूर्वादिवद्भावेन परादिवद्भावेन च किम् अनिष्टत्वं तत्र जायमानं वर्तते। यद् अनिष्टत्वं जायमानं वर्तते तस्य परिहारः कः? तस्य परिहारः यद्यपि अस्माभिः पूर्वं द्विः वा त्रिः पठितः वर्तते, पुनरपि अत्र चिन्त्यते। किं? प्रत्ययोत्तरपदयोश्च इति सूत्रभाष्यरीत्या अन्तरङ्गानपि विधीन् बहिरङ्गो लुग् बाधते इति न्यायात् प्रागेव पूर्वसवर्णदीर्घात् सुब्लुगिति भावः। अपि च अत्र इदमपि योजनीयं, प्रागेव पूर्वरूपात् सुब्लुक् भवति इति भावः। इदानीं पश्यन्तु, प्रकृते लुकः प्राक् तत्र सवर्णदीर्घस्य अपि च पूर्वरूपस्य या प्राप्तिः वर्तते सा प्राप्तिः कथं भवति इति चेत् अन्तरङ्गत्वात् भवति। प्रकृते लुक् यः वर्तते सुको धातु प्रातिपदिकयोः सः वर्तते बहिरङ्गः, सवर्णदीर्घः अपि च पूर्वरूपम् इत्युभयमपि अन्तरङ्गं वर्तते। अन्तरङ्गत्वात् आदौ वृत्तिः जायमाना आसीत् तत्र पूर्वपरनित्यान्तरङ्गापवादानाम् इत्यनेन अथ एवं खलु।
तथा चेत् अन्तरङ्गात् परन्तु अनयोः प्रवृत्त्या तु तत्र अन्तादिवच्च इत्यपि खलु तत्र उपतिष्ठते, अतः अनिष्टता जायमाना अस्ति इति चेत् तत्रैव भाष्ये एव तत्र परिभाषा उक्ता, अन्तरङ्गानपि विधीन् बहिरङ्गो लुक् बाधते। नाम अन्तरङ्गाः ये विधयः सन्ति तेषां विधीनां नाम सवर्ण पूर्वसवर्णदीर्घः इति वा अथवा तत्र पररूपविधिर्वा सः अन्तरङ्गः भवतु नाम, परन्तु तानपि यदि लुक् बहिरङ्गः अस्ति तर्हि अपि सः लुक् तान् प्रबाध्य प्रवर्तते। अतः प्रकृते गो चित्रा अस गो अस इत्यवस्थायां बहिरङ्गम् अन्तरङ्गम् अपि सवर्णदीर्घं पूर्वरूपं वा प्रबाध्य आदौ सुपोधातु प्रातिपदिकयोः इत्यनेन सुलुगेव। तर्हि सुपोः लुगेव यदा संजातः तर्हि कथं सवर्णदीर्घः भवितुम् अर्हति अथवा कथं पूर्वरूपं तत्र भवितुम् अर्हति इति कृत्वा तत्र सवर्णदीर्घाय अथवा पूर्वरूपाय तत्र निमित्तम् एव न लभ्यते। निमित्तापाये नैमित्तिकस्याप्यपायः। अतः तादृश्याः अनिष्टतायाः अस्माकं रक्षणं भवति, इष्टप्रयोगश्च लभ्यते। अस्तु, तर्हि क्व आस्म? चित्रागु इत्यत्र आस्म। कथयति अग्रे चित्रगुरिति बहुरीहौ ह्रस्वत्वे केन गोस्त्रियोरुपसर्जनस्य इत्यनेन ह्रस्वः विधीयते। ततः परं किमुच्यते? चित्राशब्दस्य पुंवत्वं केन स्त्रियाः पुंवद्भाषितपुंसकादनुं समानाधिकरणे स्त्रियामपूर्णे प्रियादिषु। चित्रागु इत्यवस्थायाम् इदानीं स्त्रियाः पुंवदिति यत् सूत्रं पठितं तस्य अर्थस्य संगतिं कुर्वन्तु। अत्र पश्यन्तु, तुल्ये प्रवृत्तिनिमित्ते यदुक्त पुंस्कम् प्रकृते चित्रा इत्यत्र यः चित्रा इति यः शब्दः वर्तते तत्र यत् तुल्यप्रवृत्तिनिमित्तकत्वं वर्तते चित्रत्वं, तद् भाषितपुंस्कत्वं भजते। भाषितपुंस्कत्वं तस्य वर्तते, अतः कृत्वा एव तुल्यप्रवृत्तिनिमित्तकत्वं वर्तते खलु। भाषितपुंस्कत्वं कथं? यतः चित्रत्वं यद् वर्तते तद् लिङ्गान्तरे अपि नपुंसकलिङ्गे वा स्त्रीलिङ्गे अपि समानरूपेण वर्तते। पुंसि अपि अस्ति एव चित्रत्वं। चित्रत्ववान् कश्चन पुमान् अपि भवितुमर्हति, चित्रत्ववान् कश्चन काचित् गौः स्त्री अपि भवितुमर्हति, चित्रत्ववान् किमपि अन्यदपि भवितुम् अर्हति। अतः कृत्वा भाषितपुंस्कः अयं वर्तते शब्दः चित्रशब्दः। अग्रे किं कथयति? तस्मात् परः ऊङः अभावः। सूत्रार्थस्य एकवारम् अत्र संगतिं कुर्वन्ति यदि तर्हि अग्रे प्रत्युदाहरणे अपि सरलता भविष्यति, अन्यत्रापि पुंवद्भावः कर्तव्यो वा न वा इति निर्णेतुं स्पष्टता भविष्यति। अयञ्च विषयः प्रकृते सूक्ष्मतया चिन्तनीयः एव, अन्यथा अग्रे पुंवद्भावनिषेधविधायकानि सूत्राणि अस्माभिः पञ्चशाणि पठनीयानि वर्तन्ते, तत्र भ्रमः यथा न स्यात्। किं कथयति? तस्मात् परः ऊङः अभावः। नाम तस्मात् भाषितपुंस्कात् शब्दात् परः ऊङ न स्यात्। तर्हि प्रकृते सत्यं तथैव अस्ति, ऊङ नास्ति खलु। चित्रा जस् गो जस् इत्यवस्थायां चित्रा इति शब्दात् परः ऊङ इति प्रत्ययः नास्ति, ऊङ इति स्त्रीप्रत्ययः नास्ति। अतः यल्लब्धं तत् यद् अपेक्षितं, या स्थितिः अपेक्षिता सा स्थितिः अस्ति एव। ऊङ अभावः यत्र तथा भूतस्य स्त्रीवाचकस्य शब्दस्य, चित्रा इति स्त्रीवाचकः एव शब्दः अत्र गृहीतः वर्तते गोशब्दस्य विशेषणत्वात्। पुंवाचकस्य एव रूपम्, अतः पुंलिङ्गे यथा रूपं भवति चित्रः तद्वद् रूपं भवति। चित्रः इति तत्र तस्य पुंवद्भावः भवति, अतः पुंवद्भावानन्तरं वयं तस्य मूलप्रातिपदिकस्य एव तत्र ग्रहणं कुर्मः चित्र। कुतः? सुपान्तलोपः भवति इति कृत्वा रूपं स्यात्। समानाधिकरणे स्त्रीलिङ्गे उत्तरपदे। ततः इदानीं चित्रा इत्यस्मात् परे तस्य समानाधिकरणशब्दः अस्ति एव खलु, गो शब्दः एवं खलु। चित्रा शब्दः स्त्रीलिङ्गे अस्ति, एकवचने बहुवचने वर्तते, एवमेव गोशब्दः अपि स्त्रीलिङ्गे वर्तते, बहुवचने वर्तते। अतः तस्य समानाधिकरणः शब्दः परे अस्ति एव, उत्तरपदत्वेन तत्र अस्ति एव गो इति। न तु पूर्ण्यां प्रियादौ च परतः। पूर्णार्थकप्रत्ययान्तः गोशब्दः नास्ति तादृशस्त्रीलिङ्गे
स्त्रीलिङ्गः वर्तते, अपि च स्त्रीलिङ्गे अपि वर्तते, एवं खलु। अपि च प्रियादिगणः अस्माभिः अधुनैव पठितः, तत्र क्वापि गोशब्दः न पठितः वर्तते। अतः चित्रा इति शब्दस्य तत्र पुंवत्वं भवति। तदेव कथितवान् अत्र व्याख्याता, बहुव्रीहौ ह्रस्वत्वे चित्राशब्दस्य पुंवत्वम् इति भावः। अतः चित्रगु इति शब्दात् पुनः सुप्रत्ययः प्रातिपदिकसंज्ञा सस्यऋत्वे विसर्गे क्षन्तव्यः। चित्रगु इत्यस्य विशिष्टत्वात् एकदेशः किं कः न्यायः सः एकदेशविकृतमनन्यवत् तस्य प्रातिपदिकसंज्ञा द्वारा ततः सुबुत्पत्तिः सस्यऋत्वे विसर्गे चित्रगुः इति शब्दः निर्मितः भवति। चित्रशब्दस्तु तदेव वर्णवैभिन्यम् इति हिन्द्यां चितकबरा इति वदामः खलु, यस्मिन् किञ्चित् कृष्णवर्णोऽपि वर्तते, श्वेतवर्णोऽपि वर्तते, नीलवर्णोऽपि वर्तते, बभ्रुवर्णोऽपि वर्तते, तादृशः गौः अथवा तादृशी गौः चित्रा इति उच्यते। तादृश्यः गावः यस्य वर्तन्ते सः चित्रगुः वर्तते इत्यर्थः। एवञ्च एवम् अस्य उदाहरणस्य अर्थः भवति। सिद्धिः च इत्थं प्रकारेण जायते। इदानीम् अग्रे प्रदत्तानाम् उदाहरणानां विषये पश्यामः। अग्रे उदाहरणं दत्तं रूपवद्भार्यः। तत्र रूपवती भार्या यस्य सः रूपवद्भार्यः किं कथयति? अत्र उपसर्जनह्रस्वः नाम भार्या इत्यस्य नित्यविभक्ति एकविभक्तिकत्वात् तत्र गोस्त्रियोर् उपसर्जनस्य इत्यनेन ह्रस्वः भवति। अपि च रूपवती शब्दस्य पुंवत्वं कुतः? सः शब्दः भाषितपुंस्कः वर्तते उक्तप्रकारेण, एवं खलु। अतः रूपवती इत्यत्र पुंवत्वं भवति। रूपवान् इति पदम् आयाति पुंवत्वेन, तस्य मूलशब्दः प्रकृते गृहीतः भवति। कुतः? सुपः लुक्त्वात्। अतः रूपवत् इति शब्दः गृह्यते। पुंवदभावः तु यदि न क्रियेत तर्हि रूपवती इत्येव शब्दः गृहीतः स्यात्। रूपवती भार्यः इति अनिष्टप्रयोगः बहुव्रीहौ स्यात्, तन्माभूत्। अतः पुंवदभावव्यवस्था पूर्वपदस्य अस्माभिः उत्तरपदे परतः दृश्यमाना वर्तते। अतः रूपवद्भार्यः इति प्रयोगो भवति इत्यर्थः। एवं किल। अधुना अग्रे कश्चन विचारः आरभ्यते, किञ्चित् दीर्घः विचारः, गभीरश्च विचारः, परन्तु सरलः विचारः। एकैकोऽपि विषयः यदि ध्यानेन श्रुतः स्यात् तर्हि सर्वस्यापि विचारस्य नूनमेव स्पष्टता भवति। कथयति ननु चित्रा जरति गौर्यस्य इति विग्रहे कथं त्रिपद बहुव्रीहिः। पश्यन्तु, मूले अपि उक्तं चित्रा जरति गौर्यस्य इति विग्रहे अनेकोक्तेः बहूनामपि बहुव्रीहिः। पश्यन्तु, प्रकृते गौः इति विशेष्यपदमेकं वर्तते। चित्रा जरति गौः, तस्य विशेष्यपदस्य विशेषणद्वयं वर्तते। चित्रा इत्येकं विशेषणं वर्तते, जरति इति च विशेषणान्तरं वर्तते, एवं खलु। तर्हि चित्रा जरति गौर्यस्य इति विग्रहे कथं त्रिपदबहुव्रीहिः? सुप्सुपा इत्येकत्वस्य विवक्षितत्वात्। सुबन्तं सुबन्तेन समस्यते इति तत्र एकत्वं, एकं सुबन्तम् एकेन सुबन्तेन सह एव समस्यते इति अस्माभिः
तत्पुरुष अव्ययीभावादारभ्य तत्पुरुषसमासं यावत् सः नियमः पठित एव खलु इति चेत् कथयति। अनेकोक्तेः इति नाम अनेकमन्यपदार्थे तत्र अनेकम् इत्युक्तम्। अनेकं च द्वयम् अपि भवितुम् अर्हति, त्रयमपि भवितुम् अर्हति, चतुष्टयमपि भवितुम् अर्हति, ततोपि अधिकं भवितुम् अर्हति। ततः शेषग्रहणात् प्रथमान्तम् इति लब्धम्। तत्र शेषग्रहणात् प्रथमान्तम् नाम अनेकं प्रथमान्तं समस्यते इति च लब्धम्। तत् कथं लब्धं तदस्माभिः विस्तरेण तत्र व्याख्यानं कृतमेव। एकस्य प्रथमान्तस्य समासः नोपपद्यते। एकस्य एव प्रथमान्तस्य तु समासः नोपपद्यते। कुतः? समास इत्यन्वर्थसंज्ञा विज्ञानात् खलु। समासः खलु नाम एकपदानाम् अनेकपदानाम् एकपदी भवनं समासः तत्र संयोजनम् उभयोः एकीकरणम् इति समाससंज्ञया एव ज्ञायते। यद् कस्यचित् एकस्य पदस्य तु सूत्रां समासः न भवितुमर्हति, तदर्थं पदद्वयं वा ततोपि अधिकानि पदानि अपेक्षितानि एव भवन्ति इति। ततश्च अर्थात् अनेकं प्रथमान्तम् इति सिद्धे पुनः अनेकग्रहणात् द्विबहूनां प्रथमान्तानां बहुव्रीहिः इति भाष्ये स्पष्टम् इति भावः खलु। नाम तदेव समास इति अन्वर्थसंज्ञा खलु। अतः एवम् अन्वर्थसंज्ञात्वम् आदाय एव तत्र अनेकं प्रथमान्तम् इति सिद्ध्यति खलु। अतः पुनः अनेकग्रहणं सूत्रे कुतः? क्व अनेकमन्यपदार्थे तद्ग्रहणात् द्विबहूनां प्रथमान्तानां नाम द्वयोः प्रथमान्तयोः वा अथवा बहूनां प्रथमान्तानां वा बहुव्रीहिः भवति इति भाष्ये तत्र सिद्धान्तितं वर्तते। भाष्ये सः विचारः उक्तः वर्तते। कथयति अग्रे किम् अत्रेति। इदानीं तत्र विग्रहे अथवा अस्मिन् प्रयोगे चित्रा जरति गौः यस्य, तत्र गौः इति विशेष्यपदम् इत्युक्तम्। अपि च तस्य चित्रा जरति इति पदद्वयं विशेषणत्वेन वर्तते। तत्र चित्रा नाम चित्राशब्दस्य अर्थविचारः अस्माभिः कृतः एव। जरति नाम तद् वृद्धावस्थापन्ना अथवा वृद्धा इति जरति इत्यस्य अर्थः। तर्हि तत्र कथयति अत्र केचित् नाम केचन अत्र एवं कथयन्ति। नाम अत्र क्व नाम त्रिपदबहुव्रीहौ इत्यर्थः। नाम त्रिपदबहुव्रीहिः यत्र भवति तत्र किं मूले किमुक्तं? चित्रा जरति गुः जरति चित्रगुर्वा। नाम विशेषणयोः मध्ये कस्य पूर्वनिपातः स्यात् अथवा कस्य पुंवद्भावः स्यात् इत्यस्मिन् विषये तत्र कामचारं प्रकटयन्ति, कामचारं कुर्वन्ति। कामचारं नाम इच्छा, यथा इच्छा तथा। पश्यन्तु, पुंवद्भावः तु अत्र नास्ति एव कथञ्चिदपि, परन्तु पुंवद्भावः कुतः नास्ति? विशेषणद्वये उपात्ते पुंवद्भावः कुतः नास्ति? तत्सर्वम् अस्माभिः युक्त्या अग्रे सूक्ष्मया युक्त्या परन्तु सरलया युक्त्या अग्रे द्रष्टव्यं वर्तते। परन्तु पश्यन्तु, विशेषणद्वयम् अस्ति। कदाचित् ते चित्रा इति विशेषणं पूर्वं प्रयुञ्जते, चित्रा जरति गुः। कदाचित् ते केचित् इत्यनेन केचन जनाः, केचन विद्वांसः इति वा। कदाचित् ते जरति इति विशेषणं पूर्वम् उक्त्वा प्रयुज्य जरति चित्रागुः इति प्रयुञ्जते। एवं किल? किञ्च पुंवद्भावः यस्य कस्यापि नास्ति। कथमिदम्?
चित्रा इति विशेषणस्यापि पुंवद्भावः नास्ति, जरति इत्यस्यापि पुंवद्भावः नास्ति। तत्र चित्रा इति विशेषणं पूर्वं प्रयुक्तं चेदपि पुंवद्भावः नास्ति, जरति इति विशेषणं पूर्वं प्रयुक्तं चेदपि पुंवद्भावः नास्ति इति केचन तथा प्रयुञ्जते इति। नाम अन्येषां मतमत्र उक्त्वा उपस्थापयन् अस्ति। अग्रे सिद्धान्ततः अस्माभिः अत्र इदमित्थन्तया कः नियमः ज्ञातव्यः तत्तु अग्रे प्रकटयिष्यते, अग्रे प्रतिपादयिष्यते। कथयति गां प्रति चित्रात्वस्य जरतीत्वस्य च विशेषणत्वात् अन्यतरस्य सप्तमी विशेषणे बहुव्रीहौ इति पूर्वनिपातः इति भावः। विशेषणद्वयं वर्तते। बहुव्रीहौ तु तत्र सप्तम्यन्तं यद्भवति अथवा विशेषणपदं यद्भवति तस्य एव पूर्वनिपातः भवति इति सामान्येन मया पूर्वमुक्तम् आसीदेव किल। यद्यपि पूर्वनिपातविषयिणी चर्चा एतावता न व्याख्यात्रा कृता वर्तते न च मूलकारेण कृता वर्तते। कुतः तत्र कश्चन विशेषः वक्तव्यः अस्ति, अतः तद्विशेष वचनपूर्वकम् अग्रे एव पूर्वनिपातविधायकं सप्तमीविशेषणे बहुव्रीहौ इति वक्ष्यते। परन्तु सद्यः सा पूर्वनिपातव्यवस्था अस्माभिः अत्र अवश्यं स्मर्तव्या भवति इति कृत्वा मया पूर्वं सप्तमीविशेषणे बहुव्रीहौ इत्यस्य विषये सामान्येन उक्तम् अस्ति। अत्र आगत्य अधुना उक्तवान् किं सप्तमीविशेषणे बहुव्रीहौ इति पूर्वनिपातः इति भावः। नाम विशेषणस्य पूर्वनिपातः भवति, तर्हि विशेषणद्वयं लब्धं, तर्हि द्वयं लब्धं चेत् अन्यतरस्य कस्यचिदेकस्य पूर्वनिपातः भवति। कस्य कर्तव्यः पूर्वनिपातः कस्य न कर्तव्यः इति तु सद्यः नियमः एव। नाम द्वयोः विशेषणयोः मध्ये उभयोः मध्ये कः तत्र तयोर्मध्ये अपि कः पूर्वम् उपयुज्येत, कः पूर्वं प्रयुज्येत, तत्र तु सद्यः कामचारः एव एतावत्पर्यन्तं। पश्चात् अस्यापि निर्णयः भविष्यति कस्य पूर्वनिपातः अथवा कामचारः एव वा इति सर्वान्ते। कामचारः नाम तदेव ऑप्शनल इति, ऑप्शनल इति वदेव। तद् वयं समग्रं सिद्धान्तं ज्ञात्वा श्रुत्वा पठिष्यामः। तत्र कथयति उभयत्रापि नैव किं कथयति सप्तमी विशेषणो इति पूर्वनिपात इति भावः। अग्रे एवं दीर्घेति तत्र उपरि उक्तं मूले किम् एवं दीर्घतन्वीजङ्घः तन्वीदीर्घजङ्घः एवमपि भवति। तत्र विग्रहः कथं दीर्घे तन्यौ जङ्घे यस्य इति विग्रहः क्रियते। एवं खलु। तर्हि अत्रापि जङ्घः इत्यस्य विशेषणद्वयं वर्तते। अतः तत्रापि इत्थं व्यवहरन्ति दीर्घा तन्वी जङ्घः इति वा अथवा तन्वी दीर्घा जङ्घः इति वा। उभयत्रापि पूर्वमध्यपदयोः पुंवत्वम् आशङ्क्याः इति। नाम प्रकृते उभयत्रापि नाम चित्रा जरति गुः जरति चित्रा गुः इत्यत्र अथवा दीर्घा तन्वी जङ्घः तन्वी दीर्घा जङ्घः इत्यत्र वा तन्वी शब्दस्य अर्थज्ञानाय कोशं पश्यन्तु, स्पष्टः विषयः भविष्यति। इत्यत्र वा जङ्घः इत्यस्य तु अर्थं वयं जानीमः एव। कस्यापि उदाहरणस्य पूर्णतया स्पष्टता तावता न भवति यावता तद्गत उदाहरणस्य शब्दानाम् अर्थपरिचयः अस्माकं न स्यात्। स च अर्थपरिचयः अस्माभिः कोशबलात् नूनमेव सम्पाद्यः। अस्तु, तर्हि किं तत्र दीर्घे किमुच्यते उभयत्रापि नाम उदाहरणद्वयेपि क्व चित्रा जरति गुः जरति चित्रा गुः इत्यत्र अथवा दीर्घः तन्वी जङ्घः तन्वी दीर्घा जङ्घः इत्यत्र वा पूर्वपदयोः पुंवत्वम् आशङ्क्याः। नाम पूर्वपदयोः नाम
चित्रा जरति इत्यनयोः वा जरति चित्रा इत्यनयोः वा दीर्घा तन्वी इत्यनयोः वा तन्वी दीर्घा इत्यनयोः वा नाम पुंवत्वम् आशङ्क्याः त्रिपद इति किमुक्तम् त्रिपदे बहुव्रीहौ प्रथमं न पुंवत् नाम तत्र त्रिपद बहुव्रीहौ यत् प्रथमं पदं वर्तते तस्य पुंवद्भावः न भवति इत्युच्यते कुतः उत्तरपदस्येति मूले उक्तं किम् उत्तरपदस्य मध्यमेन व्यवधानात् इति एवं खलु पश्यन्तु तत्र पुंवद्भावः उत्तरपदे परतः भवति इति खलु उच्यते तर्हि प्रकृते उत्तरपदत्वं क्व अस्ति मध्ये यत् पदं विद्यमानं वर्तते तत्तु उत्तरपदत्वं न भजते कुतः तत् कथयति व्याख्याता इति स्पष्टीकुर्वन् अस्ति समासचरमावयवपदस्य उत्तरपदत्वात् तृतीयमेव पदम् अत्र उत्तरपदं वाच्यम् अत्रोत्तरपदं वाच्यम् नाम समासे यदन्तिमं पदं भवति तस्यैव उत्तरपदत्वं भवति मध्ये वा अथवा आदौ वा विद्यमानस्य उत्तरपदत्वं न भवति कथयति तत्परकत्वं च मध्यमपदस्य एव अतः प्रकृत उदाहरणेषु चित्रा जरति गु इत्यत्र वा उत्तरपदत्वं यद्वर्तते उत्तरपदस्य परकत्वं यद्वर्तते उत्तरपदपरकत्वं यद्वर्तते तदुत्तरपदपरकत्वं तु मध्यमपदस्य एव वर्तते एकत्र उदाहरणाय चिन्तयन्तु चित्रा जरति गो इत्यत्र गो इत्यस्य उत्तरपदत्वं तु अथवा गु इत्यस्य उत्तरपदत्वं तु जरति इति पदस्य कृते वर्तते चित्रा इति पदस्य गो इत्यस्य उत्तरपदत्वं नास्ति कुतः मध्ये तत्र व्यवधानात् खलु मध्ये जरति इति पदेन व्यवधानं कृतं वर्तते अतः तस्य उत्तरपदत्वमेव नास्ति खलु अतः उत्तरपदस्य उत्तरपदे परतः उत्तरपदस्य अलाभात् प्रथमस्य सुतरां पुंवद्भावः भवितुं नार्हति इति उच्यते अग्रे कथयति न तु प्रथमपदस्यापि तदेव यः विषयः अधुनैव चिन्तितः प्रथमपदस्यापि तत्र गो इत्यस्य उत्तरपदत्वं न भवति कुतः तस्य मध्यमेन पदेन व्यवधानात् इत्यर्थः जरति इत्यनेन तत्र व्यवधानं कृतं वर्तते एवमेव जरति चित्रा गुः इत्यत्र चित्रा इत्यनेन व्यवधानं कृतं वर्तते एवं दीर्घः तन्वी जङ्घः इत्यत्र तन्वी इत्यनेन व्यवधानं कृतं वर्तते तन्वी दीर्घः जङ्घः इत्यत्र दीर्घः इत्यनेन व्यवधानं कृतं वर्तते अतः सर्वत्रापि प्रथमाय पदाय तत्र उत्तरपदमेव किमपि नास्ति एवं खलु आम् तर्हि प्रथमस्य तु पुंवद्भावः न भवति एषः विचारः सर्वोऽपि क्व जायमानः वर्तते त्रिपदबहुव्रीहौ जायमानः वर्तते इत्यर्थः तर्हि प्रथमपदस्य तु कथञ्चित् पुंवद्भावः न भवति इति एतावता प्रतिपादितम् अभूत् एवं किल तत्र अग्रे कथयति ननु तर्हि मध्यमपदस्य पुंवत्वं दुर्वारम् तथा चेत् मध्यमपदस्य पुंवत्वं कुर्मः कथं कुतः इत्येत् उत्तरपदपरकत्वसत्वात् इत्यत आह नाम मध्यमपदाय तु चित्रा जरति गो इत्यत्र जरति इति पदाय तु इति पदस्य कृते तु उत्तरपदत्वं लभ्यते एव खलु अतः तस्य पुंवद्भावः भवितुमर्हति इत्यतः तत्र आह किम आह नाम कथयति किं कथयति द्वितीयमपि न पुंवत् इति नाम द्वितीयं यद्वर्तते मध्ये यत् भवते वर्तते मध्ये यत् पदं वर्तते तस्या पुंवत्वं न भवति कुतः तत्र कारणं कथयति पूर्वपदत्वाभावात् इति नाम तस्या पुंवत्वं न भवति कुतः तस्य पूर्वपदत्वं नास्ति एवं खलु पूर्वपदत्वं तु प्रकृते त्रिपदबहुव्रीहौ पूर्वपदत्वं कस्य वर्तते चित्रा इत्यस्य वर्तते खलु अतः मध्ये विद्यमानस्य पूर्वपदत्वं वक्तुं न शक्यते
तदेव अग्रे कथयति उत्तरपदेन पूर्वपदम् आक्षेपः लभ्यते उत्तरपदे इति अधिकारः आयाति एव तर्हि पुंवद्भावः पूर्वपदस्य भविष्यति कदा उत्तरपदे परतः उत्तरपदे इत्यनेन उत्तरपदे इत्युच्चार्यते सत्यैव पूर्वपदम् इति आक्षेपः लभ्यते उत्तरपदम् अस्ति चेत् विशेषेण उत्तरपदम् इत्युच्यमानम् अस्ति चेत् तत्र पूर्वपदमपि अस्ति एव इति अर्थः लभ्यते अतः पूर्वपदस्यैव पुंवद्भावः भवति प्रकृते तु मध्ये यः विद्यमानं यत् पदं वर्तते मध्ये तस्य तु पूर्वपदत्वं नास्ति तस्य तु मध्यपदत्वं वर्तते अग्रे कथयति समासप्रथमावयपदमेव पूर्वपदम् समासस्य प्रथमावयवपदं यद् वर्तते तस्यैव पूर्वपदत्वं भवति मध्ये विद्यमानस्य पूर्वपदत्वं न तदेव कथयति अग्रे न तु मध्यमावयवपदमिति भावः मध्यमावयव पदमपीति भावः तस्य तु पूर्वपदत्वं नास्ति एव अतः मध्ये विद्यमानस्यापि तत्र पूर्वपदत्वाभावात् पुंवत्वं न भवति एवं खलु तत्र कथयति ननु मध्यमपदापेक्षया प्रथमस्य पूर्वपदत्वम् अस्ति मध्यमपदस्य च प्रथमपदापेक्षया उत्तरपदत्वम् अस्तीत्यत आह उत्तरपदशब्दो हीति किमुक्तं ननु मध्यमपदापेक्षया प्रथमपदस्य पूर्वपदत्वम् अस्ति मध्यमपदस्य च प्रथमपदापेक्षया उत्तरपदत्वम् अस्ति इति उत्तरपदत्वम् अस्ति इत्यत आह किमाह न मध्यमपदस्य उत्तरपदत्वं नास्ति खलु उत्तरपदत्वं तु गो इत्यस्य उत्तरपदत्वं वर्तते इत्यतः किमाह अस्तु एकवारं पठित्वा आगमिष्यामः तदा ज्ञास्यते उत्तरपदशब्दो हीति नाम उत्तरपदशब्दो हि समासे चरमावयवे रूढः नाम समासस्य चरमावयवे रूढः भवति इति अत्र पूर्वपक्षः उपस्थापितः तत्र किञ्चित् मम सन्तुष्टिर्नास्ति किमुक्तवान् ननु मध्यमपदापेक्षया प्रथमपदस्य पूर्वपदत्वम् अस्ति अङ्गीक्रियते अस्ति प्रथमपदस्य च प्रथमपदापेक्षया उत्तरपदत्वम् अस्ति कस्य मध्यमपदस्य च प्रथमपदापेक्षया उत्तरपदत्वम् अस्ति उत्तरपदपरकत्वम् अस्ति इति वक्तव्यम् अत्र तदा संगतिः अस्ति नाम मध्यमपदाय पदस्य कृते तत्र उत्तरपदपरकत्वम् अस्ति प्रथमपदस्य कृते उत्तरपदपरकत्वं नास्ति इति वक्तव्यम् इति मम भाति परकत्वम् इति योजनीयम् यथा मध्यमपदं तु मध्यमं पदं तु उत्तरपदपरकत्वं न भजते खलु तदेव च अत्रापि उच्यमानं वर्तते किम् उत्तरपदशब्दो हि समासस्य चरमावयवे रूढः इति नाम चरम नाम अन्तिम इति तर्हि अन्तिम अवयवं यद्भवति समासे अन्तिमः यः शब्दः भवति तस्यैव उत्तरपदत्वं भवति इति रूढः इति नाम वैयाकरणसमयसिद्धः इत्यर्थः नाम वैयाकरणानां समये नाम नये नाम वाङ्मये व्याकरणानां शास्त्रे सिद्धः नाम वैयाकरणैः तथा अङ्गीक्रियते उत्तरपदं नाम समासस्य अन्तिमं पदमेव उत्तरपदम् इति वदन्ति कुत्र मूले उक्तं खलु तत्र अन्या काचित् पङ्क्तिः अस्ति किम् पूर्वपदशब्दस्तु प्रथमावयवे रूढः इति वदन्ति इति केषाञ्चन मतमेव उपस्थाप्यमानं वर्तते अत्र स्वकीयं कियद् आभिमत्यं वर्तते अथवा एतद् मतं स्वयमपि स्वीकरिष्यति इति सर्वं सिद्धान्तं ज्ञात्वा स्पष्टीभविष्यति तर्हि पूर्वपदशब्दस्तु प्रथमावयवे रूढः इति वदन्ति नाम के वदन्ति एवं प्रकारेण केचिद् वदन्ति इत्यन्वयः केचन आचार्याः तथा कथयन्ति इति अन्वयः नाम इति सम्बन्धः इति एवं रीत्या पङ्क्तिद्वयस्यापि अर्थः अवगन्तव्यः इत्यर्थः एवं खलु तत्र अग्रे कथयति
तत्र प्रथमपदस्य त्रिपदबहुव्रीहौ नास्ति पुंवत्वम् इति युज्यते। एवं खलु प्रतिपादितमेव खलु। प्रथमपदस्य प्रथमपदस्य त्रिपदबहुव्रीहौ पुंवत्वं नास्ति इति युज्यते। कुतः? उत्तरपदपरगत्वाभावात्। उत्तरपदमेव तस्मात् परे नास्ति, अतः कुतः बहुव्रीहिरपि खलु। मध्यमपदस्य तु पूर्वपदत्वाभावे अपि अस्त्येव पुंवत्वं। नाम मध्यमपदस्य तु पुंवत्वं भवत्येव। नाम तस्य पूर्वपदत्वाभावे सत्यपि पुंवत्वं भवत्येव। तत् कथं कथं भवति इत्यादि वयम् अग्रिमे पाठे चिन्तयिष्यामः। अद्य तावत् एतावान् विचारः यः कृतः तं विचारं बुद्धौ स्थापयेम। इतः अग्रे केचिद् वदन्ति इति पङ्क्तेः अग्रे वस्तुतस्तु नेह पूर्वपदमाक्षिप्यते इत्यादि विचारान् अग्रे वयं पठिष्यामः। अस्यां धारायाम् एव भाव्यम्। अत्र कृतान् विचारान् बुद्धौ नूनं स्थापयामः। ततः एव अग्रे विचाराः आगमिष्यमाणाः विचाराः पौर्वापर्यसम्बन्धपूर्वकं स्फुटाः भविष्यन्ति। भवतु तर्हि अद्य अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। शुभदिनम्।